जानकी त्वां नमस्यामि सर्वपापप्रणाशिनीं दारिद्र्यरणसंहर्त्रीं भक्तानां भीष्टदायिनीं विदेहराजतनयां राघवानन्दकारिणीं भूमेर्दुहितरं विद्यां नमामि प्रकृतिं शिवां पौलस्यैश्वर्यसंहर्त्रीं भक्ताभीष्टां सरस्वतीं पतिव्रताधुरीणां त्वां नमामि जनकात्मजाम् अनुग्रहपरामृद्धि अनखां हरिवल्लभाम् आत्मविद्यां त्रयीरूपाम् उमारूपां नमाम्यहं प्रसादाभिमुखीं लक्ष्मीं क्षीराब्धितनयां शुभां नमामि चन्द्रभगिनीं सीतां सर्वाङ्गसुन्दरीं नमामि धर्मनिलयां करुणां वेदमातरं पद्मालयां पद्महस्तां विष्णुवक्षस्थलालयां नमामि चन्द्रनिलयां सीतां चन्द्रनिभाननाम् आह्लादरूपिणीं सिद्धिं शिवां शिवकरीं सतीं नमामि विश्वजननीं रामचन्द्रेष्टवल्लभां सीतां सर्वानवध्याङ्गीं भजामि सततं हृदाम्।